श्रीगुरुभ्यो नमः। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ अष्टाविंशतितमं दशकम्। अमृतमथने कालकूटाद्युत्पत्तिवर्णनं लक्ष्मीस्वयंवरवर्णनम् अमृतोत्पत्तिवर्णनं च। गरलं तरलानलं पुरस्तात् जलधेरुद्विजगालकालकूटम् अमरस्तुतिवादमोदनिघ्नः गिरिशस्तन्निपपौ भवत्प्रियार्थम्। विमथत्सु सुरासुरेषु जाता सुरभिस्तां ऋषिशून्यधास्त्रिधामन् हयरत्नमभूदथे भरत्नं द्युतरुश्चाप्सरसुरेषु तानि। जगदीश भवत्परा तदानीं कमनीया कमला बभूव देवी। अमलामवलोक्य यां विलोलः सकलोऽपि स्पृहयां बुभूव लोकः। त्वयि दत्तहृदे तदैव देव्यै हृदशेन्द्रो मणिपीठिकां व्यथारीत् सकलोपहृताभिषेचनीयैः ऋषयस्तां श्रुतिगीर्भिरप्यषिञ्चन्। अभिषेकजलानुपातिमुग्ध त्वदपाङ्गैरवभूषिताङ्गवल्लीं मणिकुण्डलपीतचेलहार प्रमुखैः साममराधयोन्वभूषन्। वर्णस्रजमातभृङ्गनादा ददनीं सा कुचकुम्भमन्दयाना पदसिञ्चितमञ्जुनूपुरा त्वां कलितप्रीलविलासमाससाद। गिरिशस्दृगिणादि सर्वदेवान् गुणभाजोऽप्यविमुक्तदोषलेशान् अवमृश्य सदैव सर्वरम्ये निहिता त्वय्यनयापि दिव्यमाला। पुरसा तरसा ममानिथैनां भुवनानां जननीमनन्यभावां त्वदुरो विलसत्तदीक्षणः श्रीवरिवृष्ट्या परिपुष्टमास विश्वम्। अतिमोहनविभ्रमा तदानीं मदयन्ती खलु वारुणी विरागात् तमसः पदवीमदास्वमेनाम् अतिमसम्माननया महासुरेभ्यः। तरुणाम्बुदसुन्दरस्तदा त्वं ननु धन्वन्तरिरुत्थितोऽम्बुराशेः अमृतं कलशे वहन् कराभ्याम् अखिलार्थिं हर मारुतालयेश। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते।